पाठसंख्या अग्निपेटिके एताः छुरिकाः
एतौ तौ एषः रामः एतस्य सहोदरः सोमः एतौ सर्वदा सहैव भवतः प्रतिदिनं प्रातः सहैव विद्यालयं गच्छतः तत्र पाठं सहैव पठतः सायं सहैव विद्यालयतः प्रत्यागच्छतः एकदा तौ मार्गे एकं धनस्यूतं प्राप्नुतः तम् आरक्षकालयं नयतः तयोः व्यवहारेण आरक्षकाधिकारी सन्तुष्टः एतौ सज्जनौ सह परधनं न इच्छतः अतः एतयोः कृते पारितोषिकं ददामि इति वदति किन्तु तौ पारितोषिकं मास्तु इति वदतः गृहं प्रत्यागच्छतः जननी जनकः च तयोः प्रशंसां कुरुतः संख्या एकादशः पाठसंख्या पञ्चमः पाठः पाठस्य नाम वर्षाकालः पाठ्यबिन्दुः बहुवचनं वर्षाकाले गगने मेघाः भवन्ति ते गर्जन्ति सौदामिन्यः स्फुरन्ति सर्वत्र जलं भवति ग्रामे मार्गाः पङ्कमयाः भवन्ति वर्षाकाले मण्डूकाः रटन्ति मयूराः नृत्यन्ति वृक्षाः पल्लविताः भवन्ति बीजानि अङ्कुरितानि भवन्ति क्षेत्राणि जलपूर्णानि सस्यसमृद्धानि च भवन्ति कृषकाः कृषिं कुर्वन्ति ते क्षेत्रेषु बीजानि वपन्ति सस्यानि वर्धयन्ति ते प्रसन्नाः भवन्ति वर्षाकाले जलाशयाः पूर्णाः भवन्ति कूपाः अपि पूर्णाः भवन्ति नद्यः जलेन परिपूर्णाः भवन्ति वर्षाकाले जनाः छत्रं धृत्वा गच्छन्ति बालकाः नौकाः निर्माय कुल्यासु प्लावयन्ति वृष्टिकारणतः देशस्य धान्यसमृद्धिः अधिका भवति वृष्टिः देशस्य जीवननाडी अस्ति संख्या त्रयोदशः पाठसंख्या षष्ठः पाठः पाठस्य नाम मथुरायात्रा पाठ्यबिन्दुः भवान् भवन्तौ भवन्तः भवती भवत्यौ भवत्यः भगवान्
अहम् अन्यत्र गच्छामि। लता पृच्छति कुत्र गच्छसि? शीला वदति विपणिं गच्छामि। लता पृच्छति कदा? शीला वदति इदानीम् एव। लता पृच्छति किमर्थं? शीला वदति वस्तूनि आवश्यकानि अतः गच्छामि। लता पृच्छति वस्तूनि कुतः आनयसि? शीला वदति विपणिमध्ये केशवलाल आपणतः आनयामि। लता वदति मम अपि वस्तूनि आवश्यकानि। अहमपि आपणम् आगच्छामि। कञ्चित्कालम् अत्र उपविशतु पश्चात् गच्छावः। शीला वदति तथैव भवतु। पाठसंख्या अष्टमः पाठः। पाठस्य नाम मम दिनचर्या। पाठ्यबिन्दुः समयः घटिकायन्त्रेण। मम नाम दिनेशः। अहं प्रातःकाले 5 उत्तिष्ठामि। अनन्तरं दन्तधावनं करोमि। मुखप्रक्षालनं करोमि। प्रातःस्मरणं करोमि। 6 सूर्यनमस्कारं करोमि। 7 स्नानं करोमि। अनन्तरं पाठं पठामि। गृहकार्यं करोमि। 8 अल्पाहारं स्वीकरोमि। 9 विद्यालयं गच्छामि। तत्र पाठान् पठामि। मध्याह्ने 12:30 भोजनं करोमि। सायंकाले 4:15 क्रीडाङ्गणे क्रीडामि। 12:15 आगच्छामि। रात्रौ 7:15 भोजनं करोमि। अनन्तरं पादोनदशवादने पाठं पठामि। 10 शयनं करोमि। रमेश त्वं कदा उत्तिष्ठसि? अहं 7:15 उत्तिष्ठामि। शारदा कदा अल्पाहारं स्वीकरोति? शारदा पादोन 8 अल्पाहारं स्वीकरोति। बालाः कदा विद्यालयं गच्छन्ति? बालाः 9:15 विद्यालयं गच्छन्ति। सायंकाले 14:15 विद्यालयस्य घण्टा नदति। वयं 5:15 गृहं गच्छामः। सुंदरम बहु उत्तमम। वाक्यविस्तरः पुस्तकं पाठसंख्या 1तः 8 पर्यन्तं पारायणं सम्पन्नम्। एवं एव प्रत्येकं पाठं वयं यदि पठामः, पठनस्य अभ्यासः भवति, वाचनस्य अभ्यासः भवति, नूतनशब्दानां परिचयः भवति, वाक्यनिर्माणस्य वाक्यरचनायाः बोधः अपि भवति। और कुछ शब्दों का या भाषा का यदि हमें परिचय नहीं है तो उसके लिए बैकग्राउंड मस्तिष्क में एक बैकग्राउंड भी तैयार होता है कि भाषा के जो प्रयोग क्षेत्र है वो हमें पता चलते हैं। नई भाषा को सीखने के लिए ये अनिवार्य है। तो 8 पाठ का हमने पारायण किया है और 16 मिनट लगी है कुल मिला के। बहुत आसानी से आराम से पढ़ा है। तो एक पाठ के लिए अधिकतम 2 मिनट है। तो बस इतना ही रखते हैं। इस पाठ को यहाँ संपन्न करते हैं। धन्यवाद।